प्रिय छात्राः, अहमस्मि डॉक्टर आलोक कुमार पाण्डेयः, ब्रजभूषण संस्कृत महाविद्यालयस्य प्राध्यापकः। अद्य भवतां समक्षम् ऑनलाइन माध्यमेन उपस्थितोऽस्मि। पूर्वस्मिन् दिवसे समासशक्ति दीपिका ग्रन्थमाश्रित्य समासस्य किं लक्षणं किंच स्वरूपं समास शब्दस्य सिद्धिः कया रीत्या भवति इत्येतत् सर्वम् अहं प्रतिपादितवान्। अद्य तु समासस्य कतिभेदाः किंच स्वरूपं किंच लक्षणम् इत्येतत् सर्वं प्रतिपादयामि। यतोहि परीक्षा दृष्ट्या प्रकरणमिदम् अति महत्वपूर्णतमं वर्तते। यद्यपि कक्षायाम् अस्य पाठः अभूत, सम्यक् रूपेण भवन्तः पठितवन्तः, तथापि पुनरभ्यासाय स्मृतिपटले शीघ्रमेव आयान्तु। एतदर्थं पुनः अहं समासस्य कतिभेदाः इति ऑनलाइन माध्यमेन प्रतिपादयामि। समासस्य लक्षण विषये भट्टोजी दीक्षितेन उदीरितं कारिका माध्यमेन सुपां सुपा तिङा नाम्ना धातुनाथ तिङां तिङा सुबन्ते नेति विज्ञेयः समासः षड्विधो बुधैः। अस्याः कारिकायाः किं तात्पर्यम् इति अत्रोच्यते। सुपां सुपा इत्यस्य तात्पर्यं सुबन्तं सुबन्तेन सह समस्यते इति प्रथमो भेदः समासस्य। अस्य उदाहरणमस्ति राजपुरुषः। अस्य विग्रहः विद्यते राज्ञः पुरुषः इति लौकिकविग्रहः, अलौकिकविग्रहः विद्यते राजनङश पुरुषषु। अत्र षष्ठीति सूत्रेण समासो भवति। तथा च सिद्धति प्रयोगः राजपुरुषः। द्वितीयो भेदः वर्तते सुपां तिङा, अर्थात सुबन्तं तिङन्तेन सह समस्यते। अस्य उदाहरणमस्ति पर्यभूषयत्। अस्य शब्दस्य सिद्धिः सह सुपा इति योग विभागम् आश्रित्य भवति। योग विभागे सति भवति सूत्रार्थः सुबन्तं समर्थेन सह समस्यते। अनेन अर्थेन सिद्धति प्रयोगः पर्यभूषयत् अनुप्यचलत् इति। तृतीयो भेदः वर्तते सुपां नाम्ना। नाम शब्दस्य अर्थः विद्यते प्रातिपदिकमिति, अर्थात सुबन्तं प्रातिपदिकेन सह समस्यते। अस्य उदाहरणं वर्तते कुम्भकारः। कुम्भं करोति इति कुम्भकारः इति लौकिक विग्रहः, कुम्भस्कारसु इति अलौकिक विग्रहः।
अत्र उपपदमतिं इति सूत्रेण समासो जायते। कार इति प्रातिपदिकं वर्तते, कुमङस् इति सुबन्तं वर्तते, तस्मात् भवति समास सिद्ध्यति प्रयोगः कुंभकारः। चतुर्थो भेदोऽस्ति सुपाम धातुना, अर्थात सुबन्तं धातुना स समस्यते। अस्य उदाहरणमस्ति कटप्रुः अजस्रजम्। पंचमो भेदोऽस्ति तिङाम तिङा, तिङन्तं तिङन्तेन स समस्यते। अस्य उदाहरणमस्ति पिबत खादता खादत मोदता। अत्र मयूरवंशकादित्वात् तिङन्तस्य तिङन्तेन स समासः। षष्ठ भेदो वर्तते तिङाम सुपा। तिङन्तं सुबन्तेन स समस्यते। अस्य उदाहरणमस्ति कृन्त विचक्षणेति यस्यां क्रियायां सा कृन्त विचक्षणाः। अस्य अर्थो विद्यते हे विचक्षण कृन्त छिन्धि इत्यर्थः। कृन्त इति तिङन्तं वर्तते, परन्तु प्रायः समासस्य भेदः चत्वारः एव स्वीकुर्वन्ति आचार्याः। अतएव कौण्डभट्टेन प्रोक्तं समासस्य चतुर्धेति प्रायो वादस्तथा परः योऽयं पूर्वपदार्थादि प्राधान्य विषयः स च। अर्थात समासस्य प्रायः चत्वारः भेदाः सन्ति। अव्ययी भाव समासः इति प्रथमो भेदः, तत्पुरुष समासः इति द्वितीयो भेदः, बहुव्रीहि समासः इति तृतीयो भेदः, द्वन्द्व समासः इति चतुर्थो भेदः। अत्र उपभेदोऽपि वर्तते। तत्पुरुष समासस्य भेदः कर्मधारय, कर्मधारयस्य भेदः दिगु समासः। परन्तु लक्षणं किमस्ति एतेषां समासानां, तर्हि उच्यते प्रायः पूर्वपदार्थ प्रधानः अव्ययी भावः, किन्तु अव्ययी भावस्येदं लक्षणं नहीं सर्वत्र सर्वस्मिन्नपि अव्ययी भाव समासे संघटते। यतोहि यदि पूर्वपदार्थ प्रधान अव्ययी भावः इति लक्षणम् अभ्युपेयते, तदा सूपप्रति उन्मत्त गंगम इत्यादौ अन्य पदार्थ प्रधानत्वात् अव्याप्ति स्यात्। उन्मत्त गंगम इति शब्दस्य अर्थो विद्यते उन्मत्ता गंगा यस्मिन् देशे।
अत्र अव्ययी भाव समासः विद्यते परंतु पूर्व पदार्थ प्रधानो नास्ति। तस्मात् अव्ययी भाव समासस्य इदं लक्षणम् अव्याप्ति घटितं वर्तते। अथ च अन्य पदार्थ प्रधानत्वात् बहुव्रीहि समासस्य आपत्ति वर्तते। तस्मात् पूर्व पदार्थ प्रधानत्वम् अव्ययी भाव समासस्य लक्षणम् इति लक्षणं नहीं सिद्धांत भूतं लक्षणमस्ति। अतएव उक्तं ग्रंथकारेण प्रायः पूर्व पदार्थ प्रधानो अव्ययी भावः, अतएव प्रायः इति प्रोक्तम्। तस्मात् सिद्धांत लक्षणं वर्तते अव्ययी भाव इति सूत्राधिकार पठितत्वम् अव्ययी भाव समासस्य लक्षणम्। एवमेव तत्पुरुष समासस्य लक्षणं विद्यते प्रायः उत्तर प्रधान प्रधान तत्पुरुषः, उत्तर पदार्थ प्रधान तत्पुरुषः, परंतु इदमपि लक्षणं नहीं सैक्तिकमस्ति। यतोहि इदं लक्षणम् अभ्युपेयते तदा अतिमालादौ इदं लक्षणं न गच्छति। अतिमालादौ नहि उत्तर पदार्थ प्रधानो विद्यते अपितु पूर्व पदार्थ प्रधानो विद्यते। तस्मात्